श्री दुर्गा देव्ये नमः। ध्यानम् ओम नागाधीश्वर विष्टनां पनिपनोक्तं चोरुरत्नावली भास्वदेहलतां दिवाकरनिभा नेत्रत्रयोद्भासिताम् माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वर भैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरवाच इत्याकर्ण बचो देव्या सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्य असुराट ततः स्वक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम्। हे धूम्रलोचनासूतं ससैन्य परिवारितः ताम् बलाद् दुष्टा केशाकर्षण विह्वलाम् तत्परित्राणदः कश्चिद् यदि वो तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिर्वाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः स्वष्ट्या सहस्राणाम् असुराणां द्रुतं ययो स दृष्ट्वा तां ततो देवीं तुहिनाचल संस्थितां जगादोच्चे प्रयाहीति मूलं शुम्भ निशुम्भयो न चेत्यप्रीत्याद् भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षण विह्वलां देव्योवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किन्तु करोम्यहम् इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचनः हुंकारेणैव तं भस्मसाचकारमृता ततः अतः क्रुद्धं महासैन्यम् असुराणां तथाम्बिका बवर्ष सायकैस्तीक्ष्णे तथा शक्तिपरस्वधये ततो धुतशठः कोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो देव्या सुवाहनः कांचित् करप्रहारेण दैत्यान्यासेन चापरान् आक्रम्य चाधरेणान्यान् स्वजघान महासुरान् केषाञ्चित् पाटयामास नखै कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक्। ऋषिन्यवाहुशिरसः पितास्तेन तथा परे पपोचरुधिरं कोष्ठाद्यन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च स्थयत्तं कृष्णं देवी केसरिना ततः चुकोपदैत्याधिपति शुंभ प्रस्फुरिताधरः आज्ञापयामास चतो चंडमुंडो महासुरो हे चंड हे मुंड बलैर्बहुभिः परिवारितो तत्र गच्छत् गत्वा च सा समानीयतां लघु केशे स्वाकृष्यवद्भावा यदि वह संशयो युधि तदा शेषायुधै सर्वै असुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामताम्बिकाम्। ओम श्री मार्कंडेय सावर्णिके मनवंतरे देवी महात्म्ये षष्ठो अध्यायः संपूर्णम्।